पञ्चाशत्तमं दशकं वत्सासुरवधवर्णनं बकासुरवधवर्णनं च तरलमधुकृद्वृन्दे वृन्दावनेथ मनोहरे पशुपशिशुभिः साकौ वत्सानुपालनलोलुपः हलधरसखो देवः श्रीमन्विचेरितधारयन् धवलमुरलीवेत्रन्नेत्राभिरामतनुद्युतिः विहितजगतीरक्षलक्ष्मीकराम्बुजलालितं ततति चरणद्वन्द्वौ वृन्दावने त्वयि पावने किमिव न बभौ सम्पत्सम्पूरितं तरुवल्लरी सलिलधरणी गोत्रक्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनाथः सञ्चारयन् खलु वात्सकं वचनदिवसे दैत्यौ वत्साकृतिं त्वमुदैक्षथाः रभसविलसत्पुच्छौ विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्धं रन्ध्रप्रतीक्षमुदीक्षितं तमथ चरणे बिभ्रद्विभ्रामयन् मुहुरुच्चकैः उकचन महावृक्षे चिक्षेपितक्षतजीवितम् निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतन जवक्षुण्णक्षोणीरुहक्षतकानने दिवि परिमिलद्वृन्दावृन्तारकाः कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे सुरभिलतमा मूर्धन्यूर्ध्वं कुतस्कुसुमावली निपतति तवेत्युक्तो बालैः सकेलमुदैरयः झटिति धनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरः सोऽयन्नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पातः पातुं गता भवदादयः चलितगरुदं प्रेक्षामासुर्भगं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरम् पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः सकिल निखिलन्नग्निप्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगात्रोट्या कोट्या तदाशु भवान् विभो खलजनभिदा चुञ्जुश्चञ्जू प्रगृह्य ददारतम् सपति सहजां संद्रष्टो वामृतां खलु पूतनाम् अनुजमखमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयय्याते तस्मिन् बके सुमनो गणे किरति सुमनोद्वृन्दौ वृन्दावनात्कृकमय्यथाः ललितमुरलीनादन्दूरान्निशम्य वधूजनैः त्वरितमुपगम्यारादारूढमोदमुदीक्षितः जनितजननी नन्दानन्दस्तमीरणमन्दिरः प्रथितवसते शौरे दूरीकुरुष्व ममामयान् इति श्रीमन्नारायणीये वत्सासुरवधवर्णनन् बकासुरवधवर्णनं चेति पञ्चाशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।